हरिः ओम्। अथ श्रीकृष्णद्वादशनामस्तोत्रम्। सूत उवाच शृणुध्वम् मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्याप्रमेयस्य नाम द्वादशकम् स्तवम्। अर्जुनाय पुरा गीतम् गोपालेन महात्मना द्वारकायाम् प्रार्थयते नित्यम् यशोदायाश्च सन्निधौ। श्रीभगवान् उवाच जानुभ्याम् अपि धावन्तम् बाहुभ्याम् अतिसुन्दरम् सकुण्डलालकम् बालम् गोपालम् चिन्तयेरुषः। प्रथमम् तु हरिम् विद्यात् द्वितीयम् केशवम् तथा तृतीयम् पद्मनाभम् तो चतुर्थम् वामनम् तथा पञ्चमम् वेदगर्भम् च षष्ठम् तु मधुसूदनम् सप्तमम् वासुदेवम् च वराहम् चाष्टमम् तथा नवमम् पुण्डरीकाक्षम् दशमम् तु जनार्दनम् कृष्णम् एकादशम् प्रोक्तम् द्वादशम् श्रीधरम् तथा। एतद्द्वादशनामानि मया प्रोक्तानि भारत कालत्रये पठेद्यस्तु तस्य पुण्यफलम् शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलम् आप्नोति मानवः इति श्रीकृष्णद्वादशनामस्तोत्रम्। श्रीकृष्णार्पणमस्तु।